अथ द्विचत्वारिंशः सर्गः। ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवस्त्रा स सम्भ्रान्ताः सर्वे लङ्कानिवासिनः विद्रुताश्च भयत्रस्ता विने दुर्मृगपक्षिणः रक्षसाम् च निमित्तानि क्रूराणि प्रतिपेदिरे ततो गतायाम् निद्रायाम् राक्षस्यो विकृताननाः तद्वनम् ददृशुर्भग्नम् तम् च वीरम् महाकपिम् सता दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकारसुमहद्रूपम् राक्षसीनाम् भयावहम् ततस्तु गिरिसङ्काशमतिकायम् महाबलम् राक्षस्यो वानरम् दृष्ट्वा पप्रच्छुर्जनकात्मजा कोऽयम् कस्य कुतो वायम् किन्निमित्तमिहागतः कथम् त्वया सहानेन संवादः कृत इत्युत आचक्ष्वनो विशालाक्षिमाभूत्ते सुभगे भयम् संवादमसि तापाङ्गे त्वया किम् कृतवानयम् अथाब्रवीत्तदा साध्वी सीता सर्वाङ्गशोभना रक्षसाम् कामरूपाणाम् विज्ञाने का गतिर्मम यूयमेवास्य जानीत योऽयम् यद्वा करिष्यति अहिरेव ह्यहेः पादान् विजानाति न संशयः अहमप्यतिभीतास्मि नैव जानामि को ह्ययम् वेद्मि राक्षसमेवैनम् कामरूपिणमागतम् वैदेह्यावचनम् श्रुत्वा राक्षस्यो विद्रुताद्रुतम् स्थिताः काश्चिद्गताः काश्चिद्रावणाय निवेदितुम् रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपम् वानरम् भीमम् रावणाय न्यवेदिषुः अशोकवनिका मध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादस्तिष्ठत्यमितविक्रमः न च तम् जानकी सीता हरिम् हरिणलोचना अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति वासवस्य भवेद्दूतो दूतो वै श्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया तेनैवाद्भुतरूपेण यत्तत्तव मनोहरम् नानामृगगणाकीर्णम् प्रमृष्टम् प्रमदावनम् न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी देवी स तेन न विनाशितः जानकी रक्षणार्थम् वा श्रमाद्वा नोपलक्ष्यते अथवा कश्रमस्तस्य सैव तेनाभिरक्षिता चारुपल्लवपत्राढ्यम् यम् सीता स्वयमास्थिता प्रवृद्धशिंशपावृक्षः स च तेनाभिरक्षितः तस्योऽग्ररूपस्योऽग्रम् त्वम् दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन वनम् तेन विनाशितम् मनः परिगृहीताम् ताम् तव रक्षो गणेश्वर कः सीतामभिभाषेत यो न स्यात्त्यक्तजीवितः राक्षसीनाम् वच श्रुत्वा रावणो राक्षसेश्वरः चिताग्निरिव जज्ज्वालकोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्याम् प्रापतन्नश्रुबिन्दवः दीप्ताभ्यामिव दीपाभ्याम् सार्चिष स्नेहबिन्दवः आत्मनः सदृशान् वीरान् किङ्करान् नाम राक्षसान् व्याधिदेशमहातेजा निग्रहार्थम् हनूमतः तेषामशीतिसाहस्रम् किङ्कराणाम् तरस्विनाम् निर्ययुर्भवनात् तस्मात् कूटमुद्गरपाणयः महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनूमद्ग्रहणोन्मुखाः ते कपिम् तम् समासाद्यतोरणस्थमवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकम् ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः आजग्मुर्वानरश्रेष्ठम् शरैरादित्यसन्निभैः मुद्गरैः पट्टिशैः शूलैः प्रासतोमरपाणयः परिवार्य हनूमन्तम् सहसा तस्थुरग्रतः हनूमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षितावाविध्यलाङ्गूलम् ननादच महाध्वनिम्
सभूत्वा तु महाकायो हनुमान् मारुतात्मजः पुच्छमास्फोटयामास लङ्कां शब्देन पूरयन् तस्यास्फोटितशब्देन महता चानुनादिना पेतुर्विहङ्गा गगनादुच्चैश्चेदमघोषयत् जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनूमान् शत्रुसैन्यानाम् निहन्ता मारुतात्मजः नरावणसहस्रम् मे युद्धे प्रतिबलम् भवेत् शिलाभिश्च प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीम् लङ्कामभिवाद्य च मैथिलीम् समर्थार्थो गमिष्यामि मिषताम् सर्वरक्षसाम् तस्य सन्नादशब्देन ते भवन्भयशङ्किताः ददृशश्च हनूमन्तम् सन्ध्यामेघमिवोन्नतम् स्वामिसन्देशनिःशङ्कास्ततस्ते राक्षसाः कपिम् चित्रैः प्रहरणैर्भीमैरभिपेतुस्ततस्ततः सतैः परिवृतः शूरैः सर्वतः स महाबलः आससादाय सम्भीमम् परिघम् तोरणाश्रितम् सतम् परिघमादाय जघानरजनीचरान् सपन्नगमिवादाय स्फुरन्तम् विनता सुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः सूदयामास वज्रेण दैत्यानिव सहस्रदृक् सहत्वा राक्षसान् वीरः किङ्करान् मारुतात्मजः युद्धाकाङ्क्षी महावीरस्तोरणम् समवस्थितः ततस्तस्माद्भयान्मुक्ताः कतिचित्तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् स राक्षसानाम् निहतम् महाबलम् निशम्य राजा परिवृत्तलोचनः समादिदेशाप्रतिमम् पराक्रमे प्रहस्तपुत्रम् समरे सुदुर्जयम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे द्विचत्वारिंशः सर्गः।